ఓం శ్రీం హ్రీం క్లీం గ్లౌం గం గణపతయే నమః వరవరద సర్వజనం మే వశమానయ స్వాహ ఓం ఐం హ్రీం శ్రీం శ్రీమాత్రే నమః శివశక్తైకరూపిణ్యై నమః ఓం నమః శివాయ ఓం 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 శ్రీ గురుభ్యో నమః మొగిలిచర్ల వేణుగోపాల దత్తాత్రేయ స్వామినే నమః ఓం నమో నారాయణాయ ఓం శ్రీ లక్ష్మీనారాయణాయ నమ. శ్రీ లక్ష్మీనారాయణ హృదయ స్తోత్రం. అధ నారాయణ హృదయ స్తోత్రం అద్యగరిష్యే నమ. అస్య శ్రీనారాయణ హృదయ స్తోత్ర మంత్రస్య భార్గవ ఋషి అనుష్టుప్ ఛందః శ్రీ లక్ష్మీనారాయణో దేవత. ఓం బీజం నమ శక్తి నారాయణాయేతి కీలకం శ్రీలక్ష్మీనారాయణ ప్రీత్యర్థే జపే వినియోగః. కరన్యాసః ఓం నారాయణః పరం జ్యోతిరితి అంగుష్టాభ్యాం నమః. నారాయణం పరం బ్రహ్మేతి తర్జనేభ్యాం నమః. ఓం నారాయణ పరో దేవ ఇతి మధ్యమాభ్యాం నమః. ఓం నారాయణ పరం ధామేతి నామికాభ్యాం నమః. ఓం నారాయణ పరో ధర్మ ఇతి కనిష్ఠికాభ్యాం నమః. ఓం విశ్వం నారాయణ ఇది కరతలకరపృష్టాభ్యాం నమః. అంగన్యాసః ఓం నారాయణ పరం జ్యోతిరితి హృదయాయ నమః. ఓం నారాయణ పరం బ్రహ్మేతి శిరసే స్వాహ. ఓం నారాయణ పరో దేవ ఇతి శిఖాయై వషట్. ఓం నారాయణ పరం ధామేతి కవచాయ హోం. ఓం నారాయణ పరో ధర్మ ఇతి నేత్రాభ్యాం వౌషట్. ఓం విశ్వం నారాయణ ఇతి అస్త్రాయ ఫట్ దిగ్బంధః. ఓం ఐంద్రాదిదశ దిశం. ఓం నమ సుదర్శనాయ సహస్రారాయ హుం ఫట్ బధ్నామి. నమశ్చక్రాయ స్వాహ ఇతి ప్రతిదిశం యోజ్యాం. అదధ్యానం ఉద్యాదాదిత్య సంకాశం పీతవాసం చతుర్భుజం శంఖచక్రగదాపాణిం ధ్యాయేల్లక్ష్మీపతిం హరిం. త్రైలోక్యాధారచక్రం తదుపరి కమటం తత్ర చానంతభోగే తన్మధ్యే భూమి పద్మాంకుశశిఖరదళం కన్నికాభూతమేరుం తత్రస్థం శాంతమూర్తిం మణిమయమకుటం కుండలోద్భాసితాంగం లక్ష్మీనారాయణాఖ్యం సరసిజనయనం సంతతం చింతయామి. అదమూలాష్టకం. ఓం నారాయణః పరం జ్యోతిరాత్మా నారాయణః పరః. నారాయణః పరం బ్రహ్మ నారాయణ నమోస్తుతే. నారాయణ పరో దేవో ధాతా నారాయణః పరః. నారాయణః పరో ధాతా నారాయణ నమోస్తుతే. నారాయణః పరం ధామ ధ్యానం నారాయణః పరః. నారాయణ పరో ధర్మో నారాయణ నమోస్తుతే. నారాయణ పరో వేద్యః విద్యా నారాయణః పరః. విశ్వం నారాయణ సాక్షాన్ నారాయణ నమోస్తుతే. నారాయణాద్విజ్ఞాజ్ఞాతో జాతో నారాయణాద్భవః. జాతో నారాయణాదింద్రో నారాయణ నమోస్తుతే. రవిర్నారాయణస్తేజః చంద్రో నారాయణో మహః. అగ్నిర్నారాయణ సాక్షాన్నారాయణ నమోస్తుతే. నారాయణ ఉపాస్యః స్యాద్గురుణా గురుర్నారాయణః పరః. నారాయణః పరో బోధో నారాయణ నమోస్తుతే. సేవ్యో నారాయణ శుద్ధో నారాయణ నమోస్తుతే. అథ ప్రార్థనా దశకం. నారాయణ
त्वमेवासीदहराख्ये हृदि स्थितः प्रेरकः प्रेर्यमाणानां त्वया प्रेरितमानसः पदाज्ञां शिरसा धृत्वा जपामि जनपावनं नानोपासनमार्गाणां भवकृद्भावबोधकः भावार्धकृद्भवातीतो भवसौख्यप्रदो भवान् तन्मायामोहितं विश्वं त्वयैव परिकल्पितं पदधिष्ठानमात्रेण सा वै सर्वार्थकारिणी त्वमेतां च पुरस्कृत्य सर्वकामान् प्रदर्शय न मे त्वदन्यस्त्रातास्ति त्वदन्यं न हि दैवतं त्वदन्यं न हि जानामि पालकं पुण्यवर्धनं यावत् संसारिको भावो मनस्थो भावनात्मकः तावत् सिद्धिर्भवेत् साध्या सर्वधा सर्वधा विभो पापिनामहमेवाग्र्यो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोऽत्र जगत्त्रये त्वयाहं नैव सृष्टश्चेन्न स्यात् तव दयालुता आमयो वा न सृष्टश्चेदौषधस्य हृदोदयः पापसङ्गपरिश्रान्तः पापात्मा पापरूपधृत् त्वदन्यः कोऽत्र पापेभ्य त्रातास्ति जगतीतले त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव सेव्यश्च गुरुस्त्वमेव सर्वं मम देवदेव प्रार्थनादशकं चैव मूलाशकमतः परं यः पठेत् शृणुयान्नित्यं तस्य लक्ष्मी स्थिरा भवेत् नारायणस्य हृदयं सर्वावेदबलप्रदं लक्ष्मीहृदयकं स्तोत्रं यदि चेत् तद्विना कृतं तत्सर्वं निष्फलं प्रोक्तं लक्ष्मी प्रोध्यति सर्वदा एतत् संकलितं स्तोत्रं सर्वकामफलप्रदं लक्ष्मीहृदयकं चैव तथा नारायणात्मकं जपेद्य संकलीकृत्य सर्वाभीष्टमवाप्नुयात् नारायणस्य हृदयमादौ जप्त्वा ततः परं लक्ष्मीहृदयकं स्तोत्रं जपेन्नारायणं पुनर्नारायणं जप्त्वा पुनर्लक्ष्मीनुतिं जपेत् पुनर्नारायणं जाप्यं संकलीकरणं भवेत् एवं मध्ये द्विवारेण जपे संकलितं तु तत् लक्ष्मीहृदयकं स्तोत्रं सर्वकामप्रकाशितं तद्वज्जपादिकं कुर्यादेतत् संकलितं शुभं सर्वान् कामानवाप्नोति आदिव्याधिभयं हरेत् गोप्यमेतत् सदा कुर्यान्न सर्वत्र प्रकाशयेत् इति गुह्यतमं शास्त्रं प्राप्तं ब्रह्मादिकैः पुरा तस्मात् सर्वप्रयत्नेन गोपयेत् साधयेत् सुधीः यत्रैतुत्पुस्तकं तिष्ठेत् लक्ष्मीनारायणात्मकं भूतपैशाचवेताल भयं नैव तु सर्वदा लक्ष्मीहृदयकं प्रोक्तं विधिना साधयेत् सुधी भृगुवारे च रात्रौ च पूजयेत् पुस्तकद्वयं सर्वदा सर्वथा सत्यं गोपयेत् साधयेत् सुधीः गोपनात् साधनाल्लोके धन्यो भवति तत्त्वतः इत्यथर्वरहस्ये उत्तरभागे नारायणहृदयं सम्पूर्णम् अध लक्ष्मीहृदयस्तोत्रम् अस्य श्रीमहालक्ष्मीहृदयस्तोत्रमहामन्त्रस्य भार्गवऋषिः अनुष्ठुपादापादीनि नानाचन्दांसि आद्यादि श्री महालक्ष्मी देवता
श्रीं बीजं ह्रीं शक्तिः ऐं कीलकम् आद्यादिमहालक्ष्मीप्रसादसिद्ध्यर्थं जपे विनियोगः ऋष्यादिन्यासः ॐ भार्गवऋषये नमः शिरसि ॐ अनुष्टुपादिनानाचन्दोभ्यो नमो मुखे ॐ आद्यादिमहालक्ष्मीदेवतायै नमो हृदये ॐ श्रीं बीजाय नमो गुह्ये ॐ ह्रीं शक्तये नमः पादयोः ॐ ऐं कीलकाय नमो नाभौ ॐ विनियोगाय नमः सर्वाङ्गे करन्यासः ॐ श्रीं मङ्गुष्ठाभ्यां नमः ॐ ह्रीं तर्जनीभ्यां नमः ॐ ऐं मध्यमाभ्यां नमः ॐ श्रीं अनामिकाभ्यां नमः ॐ ह्रीं कनिष्ठिकाभ्यां नमः ॐ ऐं करतलकरपृष्ठाभ्यां नमः अङ्गन्यासः ॐ श्रीं हृदयाय नमः ॐ ह्रीं शिरसे स्वाहा ॐ ऐं शिखाय वौषट् ॐ श्रीं कवचाय होम् ॐ श्रीं कवचाय होम् ॐ ह्रीं नेत्रत्रयाय वौषट् ॐ ऐं अस्त्राय फट् ॐ श्रीं ऐं ह्रीं ॐ श्रीं ह्रीं ऐं एते दिग्बन्धः अदध्यानं हस्तद्वयेन कमले धारयन्तीं स्वलीलया हरनूपुरसंयुक्तां लक्ष्मीं देवीं विचिन्तये कौशेयपीतवसनामरविन्दनेत्रां पद्मद्वयाभयवरोद्यतपद्महस्ताम् उद्यच्यतार्कसदृशीं परमाङ्कसंस्थां ध्यायेद्विधीशनत पादयुगां जनित्रीं पीतवस्त्रां सुवर्णाङ्गीं पद्महस्तद्वयान्वितां लक्ष्मीं ध्यायेति मन्त्रेण स भवेत् पृथिवीपतिः मातुलुङ्गं कदाकेतं पाणौ पात्रं च बिभ्रति नागं लिङ्गं च योनिं च बिभ्रतीं चैव मूर्धनि इति ध्यात्वा मानसोपचारैः सम्पूज्य शङ्खचक्रगदाहस्ते शुभ्रवर्णे सुवासिनी मम देहि वरं लक्ष्मी सर्वसिद्धिप्रदायिनी इति सम्प्रार्थ्य ॐ श्रीं ह्रीं ऐं महालक्ष्मी कमलधारिण्यै सिंहवाहिन्यै स्वाहा ॐ श्रीं ह्रीं ऐं महालक्ष्मी कमलधारिण्यै सिंहवाहिन्यै स्वाहा ॐ श्रीं ह्रीं ऐं महालक्ष्मी कमलधारिण्यै सिंहवाहिन्यै स्वाहा इति मन्त्रं जप्त्वा पुनः पूर्ववृद्धतयादि वृत्हृदयादि षडङ्गन्यासं कृत्वा स्तोत्रं पठेत् ॐ श्रीं ह्रीं ऐं महालक्ष्मी कमलधारिण्यै सिंहवाहिन्यै स्वाहा स्तोत्रम् वन्दे लक्ष्मीं परमशिवमयीं शुद्धजाम्बूनदाभां तेजोरूपां कनकवसनां सर्वभूषोज्ज्वलाङ्गीं बीजापूरं कनककलशं हेमपद्मं दधानामाद्यां शक्तिं सकलजननीं विष्णुमामवामाङ्कसंस्थाम् श्रीमत्सौभाग्यजननीं स्तौमि लक्ष्मीं सनातनीं सर्वकामफलवाप्ति साधनैकसुखावहं स्मरामि नित्यं देवेशि त्वया प्रेरितमानसः त्वदाज्ञां शिरसा धृत्वा भजामि परमेश्वरीं समस्तसम्पत्सुखदां महाश्रियां समस्तसौभाग्यकरीं महाश्रियां समस्तकल्याणकरीं महाश्रियं भजाम्यहं ज्ञानकरीं महाश्रियं विज्ञानसम्पत्सुखदां सनातनीं विचित्रवाग्भूतिकरीं मनोहराम् अनन्तसम्मोदसुखप्रदायिनीं नमाम्यहं भूतिकरीं हरिप्रियां समस्तभूतान्तरसंस्थिता त्वं समस्तभोक्तृश्वरविश्वरूपे तन्नास्ति यत्तद्व्यतिरिक्तवस्तु त्वत्पादपद्मं प्रणमाम्यहं श्रीः दारिद्र्यदुःखौघतमोपहन्त्री त्वत्पादपद्मं मयि सन्निधत्वा दीनार्तिविच्छेदनहेतुभूतैः कृपाकटाक्षैरभिषिञ्च मां श्रीः
अंब प्रसीद करुणासुदया सुधयाद्रदृष्ट्या मां त्वत्कृपाद्रवीण गेहमिवं कुरुष्व आलोकय प्रणतहृद्गतशोकहन्त्री त्वत्पादपद्मयुगलं प्रणमाम्यहं श्रीः शान्त्यै नमोऽस्तु शरणागतरक्षणायै शान्त्यै नमोऽस्तु कमनीयगुणाश्रयायै शान्त्यै नमोऽस्तु दुरितक्षयकारणायै दात्र्यै नमोऽस्तु धनधान्यसमुद्रितायै समृद्धिदायै शक्त्यै नमोऽस्तु जलितेकरसंस्तुतायै तत्यै नमोऽस्तु रजनीकरसोदरायै भक्त्यै नमोऽस्तु भवसागरतारकायै मत्यै नमोऽस्तु मधुसूदनवल्लभायै लक्ष्म्यै नमोऽस्तु शुभलक्षणलक्षितायै सिद्ध्यै नमोऽस्तु सिद्धसुपूजितायै नृत्यै नमोऽस्तु अमित दुर्गतिभञ्जनायै गत्यै नमोऽस्तु वरसद्गतिदायिकायै देव्यै नमोऽस्तु दिवि देवगणार्चितायै भूत्यै नमोऽस्तु भुवनार्तिविनाशनायै दात्र्यै नमोऽस्तु धरणीधरवल्लभायै पुष्ट्यै नमोऽस्तु पुरुषोत्तमवल्लभायै सुतीव्रदारिद्र्यविदुःखहन्त्र्यै नमोऽस्तु ते सर्वभयापहन्त्र्यै श्रीविष्णुवक्षस्थलसंस्थितायै नमो नमः सर्वविभूतिदायै जयतु जयतु लक्ष्मीर्लक्षणालङ्कृताङ्गी जयतु जयतु पद्मा पद्मसद्माभिवन्द्या जयतु जयतु विद्या विष्णुवामाङ्कसंस्था जयतु जयतु सम्यक् सर्वसम्पत्करी श्रीः जयतु जयतु देवी देवसङ्घाभिपूज्या जयतु जयतु भद्रा भार्गवी भाग्यरूपा जयतु जयतु नित्या निर्मला ज्ञानवेद्या जयतु जयतु सद्या सर्वभूतान्तरस्था जयतु जयतु रम्या रत्नगर्भान्तरस्था जयतु जयतु शुद्धा शुद्धजम्बूनदाभा जयतु जयतु कान्ता कान्तिमद्भासिताङ्गी जयतु जयतु शान्ता शीघ्रमागच्छ रम्ये सौम्ये यस्या कलायाः कमलोद्भवाद्या रुद्राश्च शक्रप्रमुखाश्च देवाः जीवन्ति सर्वेऽपि सशक्तयस्ते प्रभुत्वमाप्ताः परमायुषस्ते लिलेखनिखिले विधिर्मम लिपिं विसृज्यान्तरं त्वया विलिखितव्यमेतदिति तत्फलप्राप्तये तदन्तरफले स्फुटं कमलवासिनीं श्रीरिमां समर्पय समुद्रिकां सकलभाग्यसंसूतिकाम् कलया ते यथा देवी जीवन्ति सचराचराः तथा सम्पत्करे लक्ष्मी सर्वदा सम्प्रसीद मे यथा विष्णुर्ध्रुवे नित्यं स्वकलां संन्यवेचयत् तथैव स्वकलां लक्ष्मी मयि सम्यक् समर्पया सर्वसौख्यप्रदे देवी भक्तानामभयप्रदे अचलां कुरु यद्देन कलां मयि निवेशितां मुदा स्वां मत्पाले परमपदलक्ष्मी स्फुटकला सदा वैकुण्ठश्रीर्निवसतु कला मे नयनयोः वसेत् सत्ये लोके मम वचसि लक्ष्मीर्वरकला श्रियस्येतद्वीपे निवसतु कला मे स्वकरयोः तावन्नित्यं ममाङ्गेषु क्षीराब्धौ श्रीकला वसेत् सूर्याचन्द्रमसौ यावद्यावल्लक्ष्मीपतिश्रियाः सर्वमङ्गलसम्पूर्णा सर्वैश्वर्यसमन्विता आद्यादिश्रीमहालक्ष्मी त्वत्कलामयि तिष्ठतु अज्ञानतिमिरं हन्तुं शुद्धज्ञानप्रकाशिका सर्वैश्वर्यप्रदा मेस्तु त्वत्कलामयि संस्थिता अलक्ष्मीं हरतु क्षिप्रं
तमः सूर्यप्रभा यथा वितनोतु मम श्रेयस्त्वत्कलामयि संस्थिता ऐश्वर्यमङ्गलोत्पत्ति त्वत्कलायां निधीयते मयि तस्मात् कृतार्थोऽस्मि पात्रमस्मि स्थितेस्तव भवदावेशभाग्यार्हो भाग्यवानस्मि भार्गवी तत्प्रसादात् पवित्रोऽहं लोकमातर्नमोऽस्तु ते पुनासि मां तत्कलयैव स्मादतः समागच्छ ममाग्रतस्त्वं परं पदं श्रीर्भव सुप्रसन्ना मय्यच्युतेन प्रविशादिलक्ष्मीः श्रीवैकुण्ठस्थिते लक्ष्मी समागच्छ ममाग्रतः नारायणेन सह मां कृपादृष्ट्यावलोकय सत्यलोकस्थिते लक्ष्मी त्वं ममागच्छ सन्निधिं वासुदेवेन सहिता प्रसीद वरदा भव एतद्वीपस्थिते लक्ष्मी शीघ्रमागच्छ सुव्रते विष्णुना सहिते देवी जगन्मातः प्रसीद मे क्षीराम्बुधिस्थिते लक्ष्मी समागच्छ समाधव तत्कृपादृष्टिसुधया सततं मां विलोकय रत्नगर्भस्थिते लक्ष्मी परिपूर्णे हिरण्मये समागच्छ स्थित्वासु पुरतो मम स्थिरा भव महालक्ष्मी निश्चला भव निर्मले प्रसन्ने कमले देवी प्रसन्नहृदया भव श्रीधरे श्रीमहाभूते त्वदन्तस्थं महानिधिं शीघ्रमुद्धृत्य व्रतः प्रदर्शय समर्पय वसुन्धरे श्रीवसुदे वसुदोग्धे कृपामये तत्कोक्षिगतसर्वस्वं शीघ्रं मे सम्प्रदर्शय विष्णुप्रिये रत्नगर्भे समस्तबलधे शिवे त्वद्गर्भगत हेमादीन् सम्प्रदर्शय दर्शय रसातलगते लक्ष्मी शीघ्रमागच्छ मे पुरः अजाने परमं रूपं मातर्मे सम्प्रदर्शय आविर्भवमनोवेगात् शीघ्रमागच्छ मे पुरः मा वत्सभैरिहेत्युक्त्वा कामं गौरिव रक्ष मां देवि शीघ्रं समागच्छ धरणी गर्भसंस्थिते मातस्त्वद्भृत्योऽहं मृगये त्वां कुतूहलात् उत्तिष्ठ जागृहि त्वं मे समुत्तिष्ठ सुजागृहि अर्चयां हेमकलशां सुवर्णेन सुपूरितां निक्षेपान् मे समाकृष्य समुद्धृत्य ममाग्रतः समुन्नतानना भूत्वा समादेहि दरान्तरात् मत्सन्निधिं समागच्छ मदाहितकृपारसात् प्रसीद श्रेयसां दोग्ध्रीं लक्ष्मीर्मे नयनाग्रतः अत्रोपविशलक्ष्मीत्वं स्थिरा भव हिरण्मये सुस्थिरा भव सम्प्रीत्या प्रसीद वरदा भव आनीतां स्तु तदा देवी निधीन् मे सम्प्रदर्शय अध्यक्षणेन सहसा दत्त्वा संरक्ष मां सदा मयि तिष्ठ तदा नित्यं यथेन्द्रादिषु तिष्ठसि अभयं कुरु मे देवी महालक्ष्मीर्नमोऽस्तु ते समागच्छ महालक्ष्मी शुद्धजाम्बूनदप्रभे प्रसीद पुरतस्थित्वा प्रणतं मां विलोकय लक्ष्मीर्भुवं गता भासि यत्र यत्र हिरण्मये तत्र तत्र स्थिता त्वं मे तव रूपं प्रदर्शय क्रीडन्ते बहुधा भूमौ परिपूर्णकृपामये मम मूर्धनि ते हस्ता अविलम्बितमर्पय फलद्भाग्योदये लक्ष्मी समस्तपुरवासिनी प्रसीद मे महालक्ष्मी परिपूर्णमनोरथे अयोध्यादिषु सर्वेषु नगरेषु समास्थिते वैभवैर्विविधैर्युक्तैः समागच्छ मुदान्विते
समागच्छ ममाग्रे भव सुस्थिरा करुणारसनिष्यन्दा नेत्रद्वयविलासिनी निष्पन्न सन्निधात्स्व महालक्ष्मी त्वत्पाणिं मम मस्तके करुणासुधया मां त्वमभिषिच्य स्थिरं कुरु सर्वराजगृहे लक्ष्मी समागच्छ बलान्विते स्थित्वा सुपुरतो मेद्य प्रसादेनाभयं कुरु आदरं मस्तके हस्तं मम त्वं कृपयार्पया सर्वराजगृहे लक्ष्मी त्वत्कलामयि तिष्ठतु आद्यादि श्रीमहालक्ष्मी विष्णु वामाङ्कसंस्थिते प्रत्यक्षं कुरु मे रूपं रक्ष मां शरणागतं प्रसीद मे महालक्ष्मी सुप्रसीद महाशिवे अचला भव सम्प्रीत्य सुस्थिरा भव मद्गृहे यावत् तिष्ठन्ति वेदाश्च यावच्चन्द्रदिवाकरौ यावद्विष्णुश्च यावत् त्वं तावत् कुरु कृपां मयि चान्द्रीकला यथा शुक्ले वर्धते सा दिने दिने तथा दयाते मय्येव वर्धतामभिवर्धतां यथा वैकुण्ठनगरे यथा वै क्षीरसागरे तदा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह योगिनां हृदये नित्यं यदा तिष्ठति विष्णुना तदा मद्भवने तिष्ठ स्थिरं श्रीविष्णुना सह नारायणस्य हृदये भवति यथास्ते नारायणस्थहृदये भवति यदास्ते नारायणोऽपि तव हृत्कमले यथास्ते नारायणत्वमपि नित्यमुभौ तथैव तौ निष्ठिष्ठतां हृदि ममापि दयान्वितौ श्री विज्ञानवृद्धिं हृदये कुरु श्री सौभाग्यवृद्धिं कुरु मे गृहे श्रीः दयासुवृद्धिं कुरुतां मयि श्रीः सुवर्णवृद्धिं कुरु मे गृहे श्रीः नमां त्यजेधाश्रितकल्पवल्ली सद्भक्तचिन्तामणिकामधेनो विश्वस्य मातर्भव सुप्रसन्ना गृहे कलत्रेषु च पुत्रवर्गे आद्याजिमाये त्वमजाण्डबीजं त्वमेव साकारनिराकृतिस्त्वं त्वया धृताश्चाब्जभवाण्डसङ्घा चित्रं चरित्रं तव देवि विष्णो ब्रह्मरुद्रादयो देवा वेदाश्चापि न शक्नुयुः महिमानं तव स्तोतुं मन्दोऽहं शक्नुयां कथम् अम्ब अम्ब त्वद्वत्सवाक्यानि उक्तासूक्तानि यानि च तानि स्वीकुरु सर्वज्ञे दयालुत्वेन सादरं भवतीं शरणं गत्वा कृतार्थाः स्युः पुरातनाः इति सञ्चिन्त्य मनसा त्वामहं शरणं व्रजे अनन्तानित्यसुखिन त्वद्भक्त्या त्वत्परायणा इति वेदप्रमाणाद्दे देवि त्वां शरणं व्रजे तव प्रतिज्ञा मद्भक्ता न नश्यन्तीत्यपि कस्पचित् इति सञ्चिन्त्य प्राणान् सन्धारयाम्यहं त्वदधीनस्त्वहं मातस्त्वत्कृपामयि विद्यते यावत् सम्पूर्णकामः स्यात्ता वदे देहि दयानिधे क्षणमात्रं न शक्नोमि जीवितुं तत्कृपां विना न जीवन्ति जलजा जलं त्यक्ता जलग्रहा यथा हि पुत्रवात्सल्या जननी प्रस्नुतस्तनी वत्सं त्वरितमागच्छ सम्प्रीणयति वत्सला यदि स्यां तव पुत्रोऽहं माता त्वं यदि मामकी दयापयोधरस्तन्यसुधाभिरभिषिञ्च मां मृग्यो न गुणलेशोऽपि मयि दोषैकमन्दिरे पांसूनां वृष्टिबिन्दूनां दोषाणां च न मे मतिः पापिनामहमेवाग्र्यो दयालूनां त्वमग्रणीः दयनीयो मदन्योऽस्ति तव कोत्र जगत्त्रये
विधिनाहं न स्पृष्टश्चेन्न स्यात् तव दयालुता आमयो वा न स्पृष्टश्चेद् औषधस्य हृदोदया कृपामदग्रजा किङ्ते अहं किं वा तदग्रजः विचार्य देहि मे वित्तं तव देवि दयानिधे मातापिता त्वं गुरुसद्गतिश्री त्वमेव सञ्जीवनहेतुभूता अन्यं न मन्ये जगदेकनाथे त्वमेव सर्वं मम देवि सत्ये आद्यादिलक्ष्मीर्भव सुप्रसन्ना विशुद्धविज्ञानसुखैकदोग्रे अज्ञानहन्त्रे त्रिगुणातिरिक्ता प्रज्ञाननेत्रे भव सुप्रसन्ना अशेषवाग्याड्यमलापहन्त्री नवं नवं स्पष्टसुवाक्प्रदायिनी ममेह जिह्वाग्रसुरङ्गनर्तके भव प्रसन्ना वदने च मे श्रीः समस्तसम्पत्सु विराजमाना समस्ततेजश्च यभासमाना विष्णुप्रिये त्वं भवदीप्यमाना वाग्देवता मे नयने प्रसन्ना सर्वप्रदर्शे सकलार्ददे त्वं प्रभासुलावण्यदया प्रदोग्रे सुवर्णदे त्वं सुमुखी भव श्रीर्हिरण्मयी मे नयने प्रसन्ना सर्वार्धदा सर्वजगत्प्रसूतिः सर्वेश्वरी सर्वभयापहन्त्री सर्वोन्नता त्वं सुमुखी भव श्रीर्हिरण्मयी मे नयने प्रसन्ना समस्तविघ्नौघविनाशकारिणे समस्तभक्तोद्धरणे विचक्षणा अनन्तसौभाग्यसुखप्रदायिने हिरण्मयी मे नयने प्रसन्ना देवि प्रसीदयनीयतमाय मह्यं देवाधिनाथ भवदेवगणाभिवन्द्ये मातस्तदैव भव सन्निहितादृशोर्मे पत्या समं मम मुखे भव सुप्रसन्ना मावत्सभैरभयदानकरोत्पितस्ते मौलौ ममेति मयि दीनदयानुकम्पे मातः समर्पय मुदा करुणाकटाक्षं माङ्गल्यबीजमिह न सृजन जन्म मातः कटाक्षहेकामधुक्तव मधुक्तव मनस्तु चिन्तामणिः करस्फुरतरुः सदा नवनिधित्वमेवेन्दिरे भवे तव दयारसो मम रसायनं चान्वहं मुखं तव कलानिधिर्विविधवाञ्छितार्थप्रदं यदा रसस्पर्शनतो यशोऽपि सुवर्णता स्यात् कमले तथा ते कटाक्षसंस्पर्शनतो जनानाम् अमङ्गलानामपि मङ्गलत्वं देहीति नास्तीति वचः प्रवेशाद् भीतो रमे त्वां शरणं प्रपद्ये अतः सदास्मिन् अभयप्रदा त्वं सहैव पत्या मयि सन्निधेहि कल्पद्रुमेण मणिना सहिता सुरम्या श्रीस्ते कलामयि रसेन रसायनेन आस्तां यतो मम शिरः करदृष्टिपाद पृष्ठा सुवर्णवपुषस्थिरजङ्गमा स्युः आद्यादिविष्णो स्थिरधर्मपत्नी त्वमेव पत्या मयि सन्निधेहि आद्यादिलक्ष्मी त्वदनुग्रहेण पदे पदे मे निधिदर्शनं स्यात् आद्यादिलक्ष्मी हृदयं पठेद्यः सराज्यलक्ष्मीमचलां तनोति महादरिद्रोऽपि भवेत् धनाढ्य तदन्वये श्रीः स्थिरतां प्रयाति यस्य स्मरणमात्रेण तुष्टा स्याद् विष्णुवल्लभा तस्याभीष्टं ददत्यासु सम्पालयति पुत्रवत् इदं रहस्यं हृदयं सर्वकामफलप्रदं जपः पञ्चसहस्रन्तो पुरश्चरणमुच्यते त्रिकालमेककालं वा नरो भक्तिसमन्वितः यः पठे शृणुयाद्वापि स याति परमां श्रियं महालक्ष्मीं समुद्दिश्य निशिभार्गववासरे इदं श्रीहृदयं जत्वा पञ्चवारं धनी भवेत्
अनेन हृदयेनान्नं गर्भिण्या अभिमन्त्रितं ददाति तत्कुले पुत्रो जायते श्रीपतिः स्वयं नरेण वाधवानार्या लक्ष्मी हृदयमन्त्रिते जले पीते च तत्व्यंसे मन्दभाग्यो न जायते य अश्विनी मासि च शुक्लपक्षे रमोत्सवे सन्निहिते सुभक्त्या पठेत् तथैकोत्तरवारवृद्ध्या लभेत् सौवर्णमयीं सुवृष्टिं य भक्तोऽन्वहमेकवर्षं विशुद्धदे सप्ततिवारजापे समन्दभाग्योऽपि रमाकटाक्षा भवे सहस्राक्षशताधिकश्री ईशाङ्घ्रिभक्तिं हरिदाससादास्यं प्रसन्नमन्त्रार्धदृढैकनिष्ठां गुरो स्मृतिं निर्मलबोधबुद्धिं प्रदेहि मातः परमं पदं श्रीः पृथ्वीपतित्वं पुरुषोत्तमत्वं विभूतिवासं विविधार्थसिद्धिं सम्पूर्णकीर्तिं बहुवर्षभोगं प्रदेहि मे लक्ष्मी पुनः पुनः त्वम् वादार्थसिद्धिं बहुलोकवश्यं वयस्थिरत्वं ललनासुभोगं पौत्रादिलब्धिं सकलार्थसिद्धिं प्रदेहि मे भार्गवि जन्म जन्मनि सुवर्णवृद्धिं कुरु मे गृहे श्री सुधान्यवृद्धिं कुरु मे सुगृहे श्री कल्याणवृद्धिं कुरु मे गृहे श्रीः विभूतिवृद्धिं कुरु मे गृहे श्री ध्याये लक्ष्मीं प्रहसितमुखीं कोटिबालार्कवासां विद्युद्वन्नाम्बरवरधरां भूषणाढ्यां सुशोभां बीजापूरं सरसिजयुगं बिभ्रतिं स्वर्णपात्रं भक्त्रायुक्तां मुहुरभयदां मह्यमप्यच्युतश्री गुह्यातिगुह्यगोप्त्रे त्वं गृहाणास्मत्कृतं जपं सिद्धिर्भवतु मे देवी तत्प्रसादान्मयि स्थिता इति श्री अधर्वणरहस्ये श्रीलक्ष्मी हृदयस्तोत्रं सम्पूर्णम्। ॐ नमो नारायणाय। ॐ श्रीलक्ष्मीनारायणाय नमः। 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 श्रीलक्ष्मीनारायण हृदय स्तोत्रं सम्पूर्णम्। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। लोका समस्ता सुखिनो भवन्तु। ओम शांति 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 स्वस्ति।